ॐ सों सोमाय नमः। अथ द्वादशज्योतिर्लिङ्गस्तोत्रम्। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओंकारममलेश्वरे परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। इति ज्योतिर्लिङ्गस्तोत्रं सम्पूर्णं। जयमङ्गलं। जय नमः पार्वती शिव हर हर महादेव। ॐ सोमाय नमः। ॐ सोमाय नमः। ॐ सोमाय नमः।